अथ श्री शिवरक्षास्तोत्रम् विनियोगः। अस्य श्री शिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः श्री सदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभार संहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात्। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभार संहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात्। ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभार संहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभार संहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभार संहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभार संहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्वविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्वविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभार संहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभार संहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकण्ठः पातु मे कण्ठं स्कन्धो विश्वधुरन्धरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते
शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सिद्धिकंधरः श्रीकंठः पातु मे कंठं स्कंधो विश्वधुरंधरः भुजो भूभारसंहर्ता करो पातु पिनाकधृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तनी पातु दीनार्ता शरणागतवत्सलः उरु महेश्वरः पातु जाननी जगदीश्वरः जंगे पातु जगत्कर्ता गुल्भो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमवाप्नुयात् ग्रहभूतपिशाचाद्यास्त्रैलोक्ये विचरन्ति ये दुरादासु पलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामीदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यां जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशात् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखात्